श्री पंचमुखी हनुमान कवच। ॐ अस्य श्री पंचमुख हनुमन् मन्त्रस्य ब्रह्मा ऋषि गायत्री छन्दः। पंचमुख विराट हनुमान देवता। ह्रीं बीजं क्रौकीलकं क्रयस्त्राय फट् दिग्बन्धु। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर। यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वतु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुष्पं भीषणमं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं भयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेन्द्रतारकाख्यमं महासुरम्। जघान शरणं तस्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरं भूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यम्। पीताम्बरादिमुकुटेरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्राहं सर्वशत्रुहरं परम् शत्रुं संहर मां रक्ष श्रीमन्नपदमुद्धर। ॐ हरिमर्कटमर्केत मन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते। भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप्छन्द श्रीसीतारामचन्द्रो देवता हनुमानति बीजं वायुदेवता इति शक्तिः श्रीरामचन्द्रावर प्रसादसिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिकं विन्यसे। ॐ अञ्जनीसुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पञ्चमुख हनुमते करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ पञ्चमुख हनुमते अस्त्राय फट्। पञ्चमुख हनुमते स्वाहा इति दिग्बन्धः। वन्दे वानर नारसिंह गगराट्रोडाश्ववक्त्रान्वितम् दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरसिखेटपुस्तकसुधाकुम्भाङ्कुशाद्रिफलम् खट्वाङ्गं फणिभूरुहं दशभुजं सर्वरिवीरापहम्। ॐ श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनङ्कारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलननाय अमितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकपिसैन्यप्राणदाय दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुनसखाय सीता सहित रामवरप्रदाय षट्प्रयोगागम पञ्चमुख वीर हनुमन्मन्त्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय पं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय खें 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 खे मारणाय स्वाहा। मर्कटमर्कटाय लुं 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 आकर्षित सकल सम्पत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय धन् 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 शत्रुस्तम्भनाय स्वाहा। टं पुरमूर्तये पञ्चमुख वीर हनुमते पर्यन्त्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं गं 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 चं झं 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 गं ठं डं ढणं तन् थन् धन् दं पं फं भं भं यं रलं वं शं शं समं लं क्षं स्वाहा। इति दिग्बन्ध। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते टन् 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ रां ह्रीं ह्रूं सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 मं। मं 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 मं। सकलविषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लल्लललनरसिंहाय नीलकण्ठमूर्तये पञ्चमुखनुमते स्वाहा। ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। अञ्जनीसुताय वायुपुत्राय महाबलाय सीता शोकनिवारणाय श्रीरामचन्द्र कृपापादुकाय महावीर्य प्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुखवीर हनुते स्वाहा। भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिन्यन्तरिक्षग्रह परयंत्र परतन्त्रोच्चटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचंद्र वर प्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम्। षड्वारं पठे नित्यं सर्वरोग निवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन्नित्यं सर्वदेववशङ्करं सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यमिष्टकामार्थसिद्धिदम् नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् रुद्रावृत्तिं पठे नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तश्च महाव्याध्यादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। इति सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पञ्चमुख हनुमत्कवचम्। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिगायत्री छन्दः पञ्चमुखविराट हनुमान देवता ह्रीं बीजं क्रौकीलकं क्रयस्त्राय फट् दिग्बन्ध। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वतु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम् अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुष्पं भीषणमं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेन्द्रतारकाख्यमं महासुरम् जघान शरणं तस्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम् खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं। कौमोदकीं वृक्षं धारयन्तं कमण्डलुम् भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरं भूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यम् पीताम्बरादिमुकुटेरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्राहं सर्वशत्रुहरं परम् शत्रुं संहर मां रक्ष श्रीमन्नपदमुद्धर। ॐ हरिमर्कटमर्केत मन्त्रमिदं परिलिख्यति लिख्यति वामतले यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप्छन्द श्रीसीतारामचन्द्रो देवता हनुमानिति बीजं वायुदेवता इति शक्तिः श्रीरामचन्द्रावर प्रसादसिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिकं विन्यसे। ॐ अञ्जनीसुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पञ्चमुख हनुमते करतलकर पृष्ठाभ्यां नमः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ पञ्चमुख हनुमते अस्त्राय फट्। पञ्चमुख हनुमते स्वाहा इति दिग्बन्धः। वन्दे वानर नारसिंह गगराट्रोडाश्ववक्त्रान्वितम् दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरशिखेटपुस्तकसुधाकुम्भाङ्कुशाद्रिफलम् खट्वाङ्गं फणिभूरुहं दशभुजं सर्वरिवीरापहम्। सीता दुःख निवारणाय लंका दहनं कारणाय महाबल प्रचंडाय फाल्गुण सखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्त समुद्र निर्लंघनाय पिंगलननाय अमित विक्रमाय सूर्यबिंब फल सेवनाय दुष्ट निवारणाय दृष्टि निरालंकृताय संजीविनी संजीवितांगद लक्ष्मण महाकपि सैन्य प्राणदाय दशकंठ विध्वंसनाय रामेष्टाय महाफाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पंचमुख वीर हनुमन् मंत्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय पं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय खें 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 खे मारणाय स्वाहा। मर्कटमर्कटाय लुं लुलु लुल्लु आकर्षित सकल संपत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय धन् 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 शत्रुस्तम्भनाय स्वाहा। टं कुरुमूर्तये पंचमुख वीर हनुमते पर्यन्त्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं गं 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 चं झं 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 गं ठं डं ढणं तन् थन् धं दं पं फं भं भं यं रलं वं शं शं समं लं क्षं स्वाहा। इति दिग्बन्ध। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते टन् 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुख हनुमते करालवदनाय नरसिंहाय ॐ रां ह्रीं ह्रूर सकलभूत प्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लल्ललल नरसिंहाय नीलकण्ठमूर्तये पंचमुख हनुमते स्वाहा। ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजन निर्वाहकाय स्वाहा। ॐ अञ्जनी सुताय वायुपुत्राय महाबलाय सीता शोक निवारणाय श्रीरामचन्द्र कृपा पादुकाय महावीर्य प्रमथनाय ब्रह्माण्डनाथाय कामदाय पंचमुख वीर हनुते स्वाहा। भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिन्यन्तरिक्षग्रह परयंत्र परतन्त्रोच्चटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचन्द्र वर प्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम्। चत्वारं पठेन्नित्यं सर्वरोगनिवारणं पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करम् षड्वारं च पठेन्नित्यं सर्वदेववशङ्करं सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठेन्नित्यमिष्टकामार्थसिद्धिदम् नववारं पठेन्नित्यं राजभोगमवाप्नुयात् दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेद्ध्रुवम् रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तश्च महाव्याध्यादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। इति सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पञ्चमुख हनुमत्कवचम्। ॐ अस्य श्रीपञ्चमुख हनुमन्मन्त्रस्य ब्रह्मा ऋषिगायत्री छन्दः पञ्चमुख विराट हनुमान देवता ह्रीं बीजं क्रौकीलकं क्रयस्त्राय फट् दिग्बन्ध। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर। यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वतु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजो वपुष्पं भीषणमं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेन्द्रतारकाख्यमं महासुरम्। जघान शरणं तस्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणं भूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यम्। पीताम्बरादिमुकुटेरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्राहं सर्वशत्रुहरं परम् शत्रुं संहर मां रक्ष श्रीमन्नपदमुद्धर। ॐ हरिमर्कटमर्केत मन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय ऊर्ध्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप् छन्द। श्री सीतारामचन्द्रो देवता हनुमानति। बीजं वायुदेवता इति शक्तिः। श्रीरामचन्द्रावर प्रसादसिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिकं विन्यसे। ॐ अञ्जनीसुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय नामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पञ्चमुख हनुमते करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ पञ्चमुख हनुमते अस्त्राय फट्। पञ्चमुख हनुमते स्वाहा इति दिग्बन्धः। वन्दे वानर नारसिंह गगराट्रोडाश्ववक्त्रान्वितम् दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरशिखेटपुस्तकसुधाकुम्भाङ्कुशाद्रिफलम् खट्वाङ्गं फणिभूरुहं दशभुजं सर्वरिवीरापहम्। ॐ श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीता दुःखनिवारणाय लङ्कादहनं कारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्त समुद्र निर्लङ्घनाय पिङ्गलननाय अमित विक्रमाय सूर्यबिम्ब फल सेवनाय दुष्ट निवारणाय दृष्टि निरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकपि सैन्य प्राणदाय दशकण्ठ विध्वंसनाय रामेष्टाय महाफाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पञ्चमुख वीर हनुमन् मन्त्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय पं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय खें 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 खे मारणाय स्वाहा। मर्कटमर्कटाय लुं लुलु लुल्लु आकर्षित सकल सम्पत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय धन् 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 शत्रुस्तम्भनाय स्वाहा। टं कुरुमूर्तये पञ्चमुख वीर हनुमते पर्यन्त्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं गं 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 चं झं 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 गं ठं डं ढणं तन् थन् धं दं पं फं भं भं यं रलं वं शं शं समं लं क्षं स्वाहा। इति दिग्बन्ध। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते टन् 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 सकल शत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ रां ह्रीं ह्रूर सकल भूत प्रेत दमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 सकल विषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लल्ललल नरसिंहाय नीलकण्ठमूर्तये पञ्चमुख हनुमते स्वाहा। ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकल प्रयोजन निर्वाहकाय स्वाहा। अञ्जनी सुताय वायुपुत्राय महाबलाय सीता शोक निवारणाय श्रीरामचन्द्र कृपा पादुकाय महावीर्य प्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुख वीर हनुते स्वाहा। भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिन्यन्तरिक्षग्रह परयंत्र परतन्त्रोच्चटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पंचमुख वीर हनुमते श्रीरामचंद्र वर प्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम्। चत्वरं पठे नित्यं सर्वरोग निवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करम्। षड्वारं च पठेन्नित्यं सर्वदेववशङ्करं सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यमिष्टकामार्थसिद्धिदम् नववारं पठे नित्यं राजभोगमवाप्नुयात्। दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्। रुद्रारतिं पठे नित्यं सरसिद्धिर्भवेद्ध्रुवम्। रुद्रारतिं पठे नित्यं सरसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तश्च महाव्याध्यादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। इति सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पञ्चमुख हनुमत्कवचम्। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिगायत्री छन्दः पञ्चमुखविराट हनुमान देवता ह्रीं बीजं क्रौकीलकं क्रयस्त्राय फट् दिग्बन्धु। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर। यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। पूर्वतु वानरं वक्त्रं कोटिसूर्यसम्प्रभम् दंष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम् अत्युग्रतेजोवपुष्पं भीषणमं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलम् सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम् पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं हयाननं घोरं दानवान्तकरं परम् येन वक्त्रेण विप्रेन्द्रतारकाख्यमं महासुरम्। जघान शरणं तस्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम् मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम् एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरं भूषितम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमत्। चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यम्। पीताम्बरादिमुकुटेरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कतेशं महोत्राहं सर्वशत्रुहरं परम्। शत्रुं संहर मां रक्ष श्रीमन्नपदमुद्धर। ॐ हरिमर्कटमर्केत मन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप्छन्द श्रीसीतारामचन्द्रो देवता हनुमानिति बीजं वायुदेवता इति शक्तिः श्रीरामचन्द्रावर प्रसादसिद्ध्यर्थे जपे विनियोगः इति ऋष्यादिकं विन्यसे। ॐ अञ्जनीसुताय अङ्गुष्ठाभ्यां नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय अनामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पञ्चमुख हनुमते करतलकरपृष्ठाभ्यां नमः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायै वषट्। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ पञ्चमुख हनुमते अस्त्राय फट्। पञ्चमुख हनुमते स्वाहा इति दिग्बन्धः। वन्दे वानर नारसिंह गगराट्रोडाश्ववक्त्रान्वितम् दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरशिखेटपुस्तकसुधाकुम्भाङ्कुशाद्रिफलम् खट्वाङ्गं फणिभूरुहं दशभुजं सर्वरिवीरापहम्। ॐ श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीतादुःखनिवारणाय लङ्कादहनङ्कारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्तसमुद्रनिर्लङ्घनाय पिङ्गलननाय अमितविक्रमाय सूर्यबिम्बफलसेवनाय दुष्टनिवारणाय दृष्टिनिरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकपिसैन्यप्राणदाय। दशकण्ठविध्वंसनाय रामेष्टाय महाफाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पञ्चमुख वीर हनुमन्मन्त्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय पं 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 पौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय खें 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 खे मारणाय स्वाहा। मर्कटमर्कटाय लुं लुलु लुल्लु आकर्षित सकल सम्पत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय धन् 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 शत्रुस्तम्भनाय स्वाहा। टं कुरुमूर्तये पञ्चमुख वीर हनुमते पर्यन्त्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं गं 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 चं झं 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 गं ठं डं ढणं तन् थन् धं दं पं फं भं भं यं रलं वं शं शं समं लं क्षं स्वाहा। इति दिग्बन्ध। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते टन् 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ रां ह्रीं ह्रूर सकलभूत प्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लल्ललल नरसिंहाय नीलकण्ठमूर्तये पञ्चमुख हनुमते स्वाहा। ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकलप्रयोजननिर्वाहकाय स्वाहा। अञ्जनी सुताय वायुपुत्राय महाबलाय सीता शोक निवारणाय श्रीरामचन्द्र कृपा पादुकाय महावीर्य प्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुख वीर हनुते स्वाहा। भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिन्यन्तरिक्षग्रह परयंत्र परतन्त्रोच्चटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पञ्चमुख वीर हनुमते श्रीरामचन्द्र वर प्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम्। चत्वरं पठे नित्यं सर्वरोगनिवारणं पञ्चवारं पठे नित्यं सर्वलोकवशङ्करम्। षड्वारं च पठेन्नित्यं सर्वदेववशङ्करं सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठे नित्यमिष्टकामार्थसिद्धिदम् नववारं पठे नित्यं राजभोगमवाप्नुयात् दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम् रुद्रावृत्तिं पठे नित्यं सरसिद्धिर्भवेद्ध्रुवम् रुद्रावृत्तिं पठे नित्यं सरसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तश्च महाव्याध्यादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। इति सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पञ्चमुख हनुमत्कवचम्। ॐ अस्य श्रीपञ्चमुखहनुमन्मन्त्रस्य ब्रह्मा ऋषिगायत्री छन्दः पञ्चमुखविराट हनुमान देवता ह्रीं बीजं क्रौकीलकं क्रयस्त्राय फट् इति दिग्बन्धु। श्रीगरुड उवाच अथ ध्यानं प्रवक्ष्यामि शृणु सर्वाङ्गसुन्दर यत्कृतं देवदेवेन ध्यानं हनुमत्प्रियम्। पञ्चवक्त्रं महाभीमं त्रिपञ्चनयनैर्युतम् बाहुभिर्दशभिर्युक्तं सर्वकामार्थसिद्धिदम्। सूर्यसम्प्रभम्। दष्ट्राकरालवदनं भ्रुकुटीकुटिलेक्षणम्। अस्यैव दक्षिणं वक्त्रं नारसिंहं महाद्भुतम्। अत्युग्रतेजो वपुष्पं भीषणमं भयनाशनम्। पश्चिमं गारुडं वक्त्रं वक्रतुण्डं महाबलम्। सर्वनागप्रशमनं विषभूतादिकृन्तनम्। उत्तरं सौकरं वक्त्रं कृष्णं दीप्तं नभोपमम्। पातालसिंहवेतालज्वररोगादिकृन्तनम्। ऊर्ध्वं भयाननं घोरं दानवान्तकरं परम्। येन वक्त्रेण विप्रेन्द्रतारकाख्यमं महासुरम्। जघान शरणं तस्यात् सर्वशत्रुहरं परम्। ध्यात्वा पञ्चमुखं रुद्रं हनुमन्तं दयानिधिम्। खड्गं त्रिशूलं खट्वाङ्गं पाशमङ्कुशपर्वतम्। मुष्टिं कौमोदकीं वृक्षं धारयन्तं कमण्डलुम्। भिन्दिपालं ज्ञानमुद्रा दशभिर्मुनिपुङ्गवम्। एतान्यायुधजालानि धारयन्तं भजाम्यहम्। प्रेतासनोपविष्टं तं सर्वाभरणं भूषितम्। दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवं हनुमद्विश्वतोमुखम्। पञ्चास्यमच्युतमनेकविचित्रवर्णवक्त्रं शशाङ्कशिखरं कपिराजवर्यम्। पीताम्बरादिमुकुटेरूपशोभिताङ्गं पिङ्गाक्षमाद्यमनिशं मनसा स्मरामि। मर्कटेशं महोत्राहं सर्वशत्रुहरं परम्। शत्रुं संहर मां रक्ष श्रीमन्नपदमुद्धर। ॐ हरिमर्कटमर्केत मन्त्रमिदं परिलिख्यति लिख्यति वामतले। यदि नश्यति नश्यति शत्रुकुलं यदि मुञ्चति मुञ्चति वामलता। ॐ हरिमर्कटाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वकपिमुखाय सकलशत्रुसंहारकाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय दक्षिणमुखाय करालवदनाय नरसिंहाय सकलभूतप्रमथनाय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पश्चिममुखाय गरुडाननाय सकलविषहराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय उत्तरमुखाय आदिवराहाय सकलसम्पत्कराय स्वाहा। ॐ नमो भगवते पञ्चवदनाय पूर्वमुखाय हयग्रीवाय सकलजनवशकराय स्वाहा। अस्य श्री पञ्चमुखी हनुमत्कवचस्तोत्रमन्त्रस्य श्रीरामचन्द्र ऋषिरनुष्टुप्छन्द। श्रीसीतारामचन्द्रो देवता हनुमानिति। बीजं वायुदेवता इति शक्तिः। श्रीरामचन्द्रावर प्रसादसिद्ध्यर्थे जपे विनियोगः। इति ऋष्यादिकं विन्यसे। नमः। ॐ रुद्रमूर्तये तर्जनीभ्यां नमः। ॐ वायुपुत्राय मध्यमाभ्यां नमः। ॐ अग्निगर्भाय नामिकाभ्यां नमः। ॐ रामदूताय कनिष्ठिकाभ्यां नमः। ॐ पञ्चमुख हनुमते करतलकर पृष्ठाभ्यां नमः। ॐ अञ्जनीसुताय हृदयाय नमः। ॐ रुद्रमूर्तये शिरसे स्वाहा। ॐ वायुपुत्राय शिखायैव षट्। ॐ अग्निगर्भाय कवचाय हुम्। ॐ रामदूताय नेत्रत्रयाय वौषट्। ॐ पञ्चमुख हनुमते अस्त्राय फट्। पञ्चमुख हनुमते स्वाहा इति दिग्बन्धः। वन्दे वानर नारसिंह गगराट्रोडाश्ववक्त्रान्वितम् दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचा हस्ताब्जैरशिखेटपुस्तकसुधाकुम्भाङ्कुशाद्रिफलम् खट्वाङ्गं फणिभूरुहं दशभुजं सर्वरिवीरापहम्। ॐ श्रीरामदूताय अञ्जनेयाय वायुपुत्राय महाबलपराक्रमाय सीता दुःखनिवारणाय लङ्कादहनङ्कारणाय महाबलप्रचण्डाय फाल्गुणसखाय कोलाहल सकल ब्रह्माण्ड विश्वरूपाय सप्त समुद्र निर्लङ्घनाय पिङ्गलननाय अमित विक्रमाय सूर्यबिम्ब फल सेवनाय दुष्ट निवारणाय दृष्टि निरालङ्कृताय सञ्जीविनी सञ्जीविताङ्गद लक्ष्मण महाकपिसैन्य प्राणदाय दशकण्ठ विध्वंसनाय रामेष्टाय महाफाल्गुन सखाय सीता सहित रामवर प्रदाय षट्प्रयोगागम पञ्चमुख वीर हनुमन् मन्त्र जपे विनियोगः। ॐ हरिमर्कटमर्कटाय बं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय पं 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 वौषट् स्वाहा। ॐ हरिमर्कटमर्कटाय खें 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 खे मारणाय स्वाहा। मर्कटमर्कटाय लुं लुलु लुल्लु आकर्षित सकल सम्पत्कराय स्वाहा। ॐ हरिमर्कटमर्कटाय धन् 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 शत्रुस्तम्भनाय स्वाहा। टं पुरमूर्तये पञ्चमुख वीर हनुमते पर्यन्त्र परतन्त्रोच्चाटनाय स्वाहा। ॐ कं गं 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 चं झं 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 गं ठं डं ढणं तन् थन् धं दं पं फं भं भं यं रलं वं शं शं समं लं क्षं स्वाहा। इति दिग्बन्ध। ॐ पूर्वकपिमुखाय पञ्चमुख हनुमते टन् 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 सकल शत्रु संहरणाय स्वाहा। ॐ दक्षिणमुखाय पञ्चमुख हनुमते करालवदनाय नरसिंहाय ॐ रां ह्रीं ह्रूर सकल भूत प्रेत दमनाय स्वाहा। ॐ पश्चिममुखाय गरुडाननाय पञ्चमुख हनुमते मं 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 सकल विषहराय स्वाहा। ॐ उत्तरमुखाय आदिवराहाय लल्ललल नरसिंहाय नीलकण्ठमूर्तये पञ्चमुख हनुमते स्वाहा। ऊर्ध्वमुखाय हयग्रीवाय रुं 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 रुद्रमूर्तये सकल प्रयोजन निर्वाहकाय स्वाहा। ॐ अञ्जनी सुताय वायुपुत्राय महाबलाय सीता शोक निवारणाय श्रीरामचन्द्र कृपा पादुकाय महावीर्य प्रमथनाय ब्रह्माण्डनाथाय कामदाय पञ्चमुख वीर हनुते स्वाहा। भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिन्यन्तरिक्ष ग्रह परयंत्र परतन्त्रोच्चटनाय स्वाहा। सकल प्रयोजन निर्वाहकाय पञ्चमुख वीर हनुमते श्रीरामचन्द्र वर प्रसादाय जं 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 स्वाहा। इदं कवचं पठित्वा तु महाकवचं पठेन्नरः एकवारं जपेत् स्तोत्रं सर्वशत्रुनिवारणं द्विवारं तु पठेन्नित्यं पुत्रपौत्रप्रवर्धनं त्रिवारं च पठेन्नित्यं सर्वसम्पत्करं शुभम्। षट्वरं पठे नित्यं सर्वरोग निवारणं। पञ्चवारं पठेन्नित्यं सर्वलोकवशङ्करम्। षड्वारं च पठेन्नित्यं सर्वदेववशङ्करम्। सप्तवारं पठेन्नित्यं सर्वसौभाग्यदायकम्। अष्टवारं पठेन्नित्यमिष्टकामार्थसिद्धिदम्। नववारं पठेन्नित्यं राजभोगमवाप्नुयात्। दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। रुद्रावृत्तिं पठेन्नित्यं सर्वसिद्धिर्भवेद्ध्रुवम्। निर्बलो रोगयुक्तश्च महाव्याध्यादिपीडितः कवचस्मरणेनैव महाबलमवाप्नुयात्। इति सुदर्शन संहितायां श्रीरामचन्द्र सीता प्रोक्तं श्री पञ्चमुख हनुमत्कवचम्। श्री पंचमुखी हनुमान निर्वञ्च समाप्तम्।